पूर्वम् अस्माभिः सुगन्धशब्दस्य रूपं किञ्चित् दृष्टमासीत्। इदानीं तथैव वाच् इति सकारान्तपदस्य किञ्चित् रूपम् अवलोकयामः। सुगन् वाच् इत्यनयोः कश्चित् लघु भेदः वर्तते। यदि रूपाणि परिशीलयामः सुगणा सुगन्भ्याम् सुगन्भिः इति आसीत्, तत्र सर्वत्र प्रायेण सुगन् इति तिष्ठति एव अनन्तरं प्रत्ययः। किन्तु वाच् शब्दस्य वाचा वाग्भ्याम् वाग्भिः, तर्हि कथमपि चकारस्य स्थाने गकारेण आगतमस्ति। एतत् परिवर्तनं कुतः इति पुनः वयम् आवृत्तिं कुर्मः। तर्हि आदौ सर्वप्रथमं यथावत् कुर्मः, नाम सुप्रत्ययेषु अन्यतमः योजनीयः, अतः स्वौजस् इति सूत्रं नियोक्तव्यम्। अतः ज्ञाप्रातिपदिकात् इत्यस्य अधिकारे सति प्रातिपदिकसंज्ञा आवश्यकी, अतः अर्थवत् अधातुः अप्रत्ययः प्रातिपदिकम् इत्यनेन वाच् प्रातिपदिकसंज्ञां प्राप्नोति। अनन्तरं स्वौजस् इति एकविंशति प्रत्ययान् वर्णयति, तेषु कथमः प्रत्ययः इति ज्ञातुं सुपः त्रीणि त्रीणि एकवचन द्विवचन बहुवचनानि एकशः, अपि च तिङः सुपः त्रीणि त्रीणि विभक्तिश्च। अस्तु, तेन इदानीं ज्ञातमस्ति यद् वयं सुप्रत्ययं योजयामः, यतः एषः प्रत्ययः सप्तम्यान्त एकवचन और बहुवचनरूपं सूचयति। पुनः इदानीम् एतस्य प्रत्ययस्य परिष्कारः आवश्यकः। अत्र हलन्त्यम् इत्यनेन पुनः तस्य लोपः अदर्शनं लोपः इत्येताभ्यां लोपः कार्यः। पूर्वम् अन्ते स्थितस्य सकारस्य मकारस्य वा रक्षणमासीत् न विभक्तौ तुस्माः इत्यनेन, किन्तु अत्र पकारः तवर्गे अन्यतमः न, पुनः मकारः न सकारः न, अतः लुप्यते। अग्रे किम्? इदानीं वाच् सु इत्यभवत्। पूर्वं यदा वयम् अन्ते स्थितस्य कस्यचित् अक्षरस्य परिवर्तनं कारयितुम् इष्टवन्तः, तदा पदसंज्ञां कृत्वा ससजुषोः रुः इत्यनेन परिवर्तनं कृतमासीत्। अत्र वयं चकारस्य स्थाने अन्यत् किमपि आनेतुम् इच्छामः, किन्तु सुप्तिगन्तं पदम् इत्येन वाच् सु इत्यस्य पदसंज्ञा न तु वाच् मात्रस्य। किन्तु पाणिनेः तन्त्रमस्ति यत् एतादृशेषु अवसरेषु वाच् इति भागमात्रस्यापि पदसंज्ञा कार्या। अतः अत्र सूत्रमस्ति स्वादिषु असर्वनामस्थाने पदम् इति। असर्वनामस्थानम् इति पुनः सुडनपुंसकस्य, सुट् नाम सु औ जस् अम् औट् इति पञ्चप्रत्ययाः। तर्हि नपुंसकलिङ्गपदानि वर्जयित्वा यदि सु औ जस् अम् औट् वा न नास्ति, तर्हि पूर्वस्थितस्य भागस्य पदसंज्ञा भवति, नाम अत्र शस् इत्यारभ्य बहुषु प्रत्ययेषु, न केवलं सुप्रत्ययेषु किन्तु तद् आरभ्य अनेकाः प्रत्ययाः सन्ति, तादृशेषु अवसरेषु पूर्वस्थितस्य भागस्य पदसंज्ञा कार्या। अत्र वाच् इति अस्ति, तदनन्तरं सु इति अस्ति। सु इति असर्वनामस्थानम्, यतः सु इति असर्वनामस्थानमस्ति वाच् इत्यस्य पदसंज्ञा भवति,
वाचित्यस्य पदसंज्ञा भवति तदनन्तरं वयं पुनः परिवर्तनं कर्तुं शक्नुमः। अत्र चकारस्य स्थाने गकारः आनीतव्यः। पुनः यदि वयं वर्णमालां स्मरामः यदि तिर्यक्षः गच्छामः तत्र आस्यमिति आसीत्। उदाहरणार्थं अकुह विसर्जनीयाः कण्ठ्याः इचु यशाः तालव्याः इत्यादीनि सूत्राणि सन्ति। यदि स्तबशः गच्छामः तर्हि अल्पप्राणः महाप्राणः घोष अल्पप्राणः घोष महाप्राणः इत्येवं गच्छति। तर्हि यदि चकारस्य स्थाने गकारः आनेतव्यः चकारः तु प्रथमस्तम्भे तिष्ठति किन्तु च वर्गे, गकारः तृतीयस्तम्भे तिष्ठति किन्तु कवर्गे। अतः अत्र परिवर्तनद्वयं भवति। एकमस्ति यद् प्रथमस्तम्भात् तृतीयस्तम्भपर्यन्तगमनम्, द्वितीयपरिवर्तनमस्ति यत् चक्चवर्गस्य स्थाने कवर्गादेशः। पाणिनिना कः क्रमः विहितः? सः प्रथमम् आस्यस्य परिवर्तनं कारयति अत्र, तदनन्तरं प्रयत्नेन परिवर्तनं कारयति। अतः प्रथमं चकारस्य स्थाने कवर्गादेशः, चवर्गस्य स्थाने कवर्गादेशः। सूत्रमस्ति चोहुक्कुः। अनुवर्तनमस्ति झलि अन्ते च पदस्य। पदस्य इत्यस्य कुतः पदस्य अधिकारः इति दृष्टमेव आसीत् अस्माभिः स्वादिषु असर्वनामस्थाने इति। इतोपि अनुवृत्तिः अस्ति झलि अन्ते च। अत्र वाच् इति पदस्य अन्ते तिष्ठति, अतः अन्ते इत्यस्य नियुक्तिः। अतः च वर्गस्य स्थाने कवर्गादेशः भवति। स्थानीन्तरतमः इत्यस्मात् चकारः अल्पप्राणः अघोषः अस्ति, अतः तस्य स्थाने ककारः एव आगच्छति, यतः एषः ककारोऽपि अल्पप्राणः अघोषः। तर्हि इदानीं च वर्गस्य स्थाने ककारेण आगतम्। इदानीं द्वितीयपरिवर्तनम् आवश्यकम् यद् ककारस्य स्थाने गकारः। तत् कुतः? सूत्रमस्ति झलां जशोन्ते, नाम झल् इत्येतेषां स्थानेषु जश् आदेशः भवति पदान्ते। किमर्थं जश् आदेशः? यतः जश् वर्णमालायाः वर्गीयव्यञ्जनानां तृतीयस्तम्भं गृह्णाति। जबगडदश् जबगडद इति तृतीयवर्गीयव्यञ्जनानि। अतः इदानीं चकारात् गकारादेशः आगतः। एषा सामान्यप्रक्रिया। अनेन वाग्भ्यां वाग्भिः इत्येवं सर्वत्र गकारादेशो भवति। किन्तु अत्र सप्तम्यन्तबहुवचनरूपं वाक्षु इति अपेक्षितमस्ति, नाम ककारः अपेक्षितः। किन्तु अस्माभिः ककारस्य स्थाने गकारेण आनीतमस्ति। तर्हि किं तद् निवारणीयं कथमपि? न। प्रथमं चकारस्य स्थाने ककारः, पुनः ककारस्य स्थाने गकारः, इदानीं पुनः कथमपि गकारस्य स्थाने ककारः आनीतव्यः। किन्तु यतः सकारस्य स्थाने अपि षकारः आनीतव्यः, अपि च त्रिपद्यां वर्तते पूर्वत्र सिद्धम् इति, अतः अत्र क्रमः पालनीयः। प्रथमं सकारस्य स्थाने षकारादेशः आनीतव्यः। सूत्रमिदम् आदेशप्रत्यययोः इति। अनुवृत्तिः बहु अस्ति, नाम संहिताविषये आदेशप्रत्यययोः अपदान्तस्य सः मूर्धन्यादेशः भवति यदि पूर्वं
इनकु भवतः। पुनः यदि पूर्वम इनकु अस्ति नाम इनकोः पूर्वम अस्ति तदा सकारस्य स्थाने मूर्धन्यादेशः भवति। कीदृशस्य सकारस्य स्थाने अपदान्तस्य सकारस्य स्थाने पुनः आदेश प्रत्यययोः सकारान्तस्य अपदान्तस्य स्थाने सैव स्थितिः अत्र यतः एषः सकारः पदान्ते नास्ति तदनन्तरं उकारः वर्तते अपि च प्रत्ययः अस्ति अतः प्रत्ययस्य अपदान्तस्य सकारस्य स्थाने मूर्धन्यादेशः कार्यः। सकारस्य स्थाने मूर्धन्यादेशः नाम मूर्धनि षकारः। पूर्वं किं वर्तते कवर्गस्य अन्यतमः कवर्गे गकारोपि स्थितः अतः इन्कोः आदेशस्य सह अपदान्तस्य मूर्धन्यः संहितायाम्। तर्हि एतेन सूत्रेण पुनः सकारस्य स्थाने षवर्गादेशो अभवत्। इदानीम् अस्माभिः पूर्वमेव उक्तमासीत् यत् गकारस्य स्थाने ककारादेशो विहितः इति। सः कुतः खरि च एतदपि सूत्रं त्रिपद्यामेव वर्तते। आदेशप्रत्यययोः इति तृतीयपादे खरि च इति चतुर्थपादे। अत्र अनुवृत्तिः अस्ति झलां चर्। चर् इति वर्गीयव्यञ्जनानां प्रथमं गृह्णाति। इतोपि किञ्चिदपि गृह्णाति किन्तु वर्गीयव्यञ्जनानां प्रथमं गृह्णाति। तर्हि स्थानेन्तरतमः इत्यनेन इदानीं तृतीयवर्गात् इत्युक्ते जबगडदश् इत्यस्मात् प्रथमव्यञ्जनं गृह्णाति। चटत कप। पुनः स्थानेन्तरतमः इत्यस्मात् इकुः विसर्जनीयाः कण्ठ्याः इत्यस्मात् पुनः ककारः गृहीतः। अनेन इदानीं वाक्षु इति रूपं सिद्धम्। यदि विशेषं पुनः अवलोकयामः सर्वप्रथमं चकारस्य स्थाने गकारादेशः आसीत् चोः कुः इत्यनेन। एतेन चवर्गस्य स्थाने कवर्गादेशः अभवत्। पुनः कवर्गस्य ककारस्य स्थाने गकारः नाम तृतीयवर्गीयव्यञ्जनं प्रति गमनम्। एषा सामान्यप्रक्रिया। अनेन वाग्भ्यां वाग्भिः वाग्भ्यः इत्यादीनि रूपाणि सिद्धानि। वाक्षु इत्यत्र कश्चित् विशेषो वर्तते अतः सकारस्य स्थाने मूर्धन्यषकारः आनेतव्यः आसीत् अपि च गकारस्य स्थाने पुनः कथमपि ककारः आनेतव्यः अभवत्। कः क्रमः इति ज्ञातुम् अत्र पूर्वत्रासिद्धम् इत्यस्मात् एष एव क्रमः विहितः। प्रथमम् आदेशप्रत्यययोः इत्यनेन सकारस्य स्थाने मूर्धन्यषकारादेशः अनन्तरं खरि च इत्यनेन गकारस्य स्थाने चर्रादेशः नाम ककारादेशः। अनेन वाक्षु इति रूपं सिद्धम्।